स्योनैव एनगुं सुषदा सुषेवा सुषेति सुसदा सुषेवा भूता सुषेवेति सुषेवा भूता विशति विशति विशतिना एनगुंस्ति अस्ति ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति सहस्रं सहस्रतमी सहस्रतम्यनु सहस्रतमीति सहस्रतमी वेदी एति सहस्रतमी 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 विधि सहस्रतमी सहस्रमिति यद् प्राचीमुत्सृजे सृजेत् सहस्रं सृजेदित्युतो सृजेत् सहस्रगो सहस्रतमी सहस्रतम्यनु सहस्रतमीति सहस्रतमी तद् सहस्रं सहस्रमप्रज्ञात्रम् अप्रज्ञात्रगुं सुवर्गम् अप्रज्ञात्रमित्यप्राज्ञात्रम् स्वर्गं लोकं स्वर्गमिति सुवहागं लोकं न प्राजानीयात् प्रतीचीभूतो सृजति तागुं सहस्रं सहस्रमनु अनुपर्यावर्तते पर्यावर्तते सा पर्यावर्तत इति परि आवर्तते प्रजानति प्रजानति सुवर्गं प्रजानतीति प्राजानति स्वर्गं लोकं स्वर्गमिति सुवहागं लोकमेति यजमानमभिसृजति क्षिप्रे क्षिप्रे सहस्रं सहस्रं प्रजायते जायत उत्तमा नीयते हरेत्युदुत्तमा नीयते प्रथमा देवा देवान् गच्छति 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 वै देवा देवाः स्वर्गकामा एतां स्वर्गकामा इति स्वर्गकामाः षड्रात्रं षड्रात्रमपश्यन् षड्रात्रमिति षड्रात्रम् अपश्यन्तं तमाहरन्तेन ततः वै ते सुवर्गं स्वर्गं लोकं स्वर्गमिति सुवहागं लोकमायनुये एवं विद्वागुंसः षड्रात्रमासते षड्रात्रमिति षड्रात्रमासते सुवर्गं स्वर्गमेव स्वर्गमिति सुवहागं लोकं लोकयन्ति देवसत्रं देवसत्रं वै देवसत्रमिति देवसत्रं वै षड्रात्रः प्रत्यक्षं षड्रात्र इति षड्रात्रः प्रत्यक्षं हि प्रत्यक्षमिति प्रत्यक्षं एतानि पृष्ठानि एवं विद्वागुंसः षड्रात्रमासते षड्रात्रमिति षड्रात्रमासते साक्षादेव साक्षादिति साक्षादेव देवताः अभ्यारोहन्ति षड्रात्रः आरोहन्ति षड्रात्रो भवति षड्रात्र इति षड्रात्रः भवति षड्वैर्णवः षड्पृष्ठानि पृष्ठैरेव आरोहन्तीत्यनो आरोहन्ति संवत्सरमिति संवत्सरे संवत्सर एव संवत्सर इति संवत्सरे प्रतिष्ठन्ति बृहद्रथन्तराभ्यामिति बृहद्रथन्तराभ्यां रथन्तरमसौ असौ बृहद् आभ्यामेव यन्त्यथो अथो इत्यथो एव प्रतिष्ठन्त्येते यज्ञस्याञ्जसायनी श्रुति अञ्जसायनी इत्यञ्जसायनी श्रुतिभ्यामेव सुवर्गं स्वर्गमिति सुवहागं लोकयन्ति त्रिनवः त्रिमृदुष्टोमो अग्निष्टोम इत्यग्ने स्तोमः तेज एव अवरुन्धते पञ्चदशो भवति पञ्चदश इन्द्रियम् एवावरुन्धते
सप्तदशः सप्तदश इति सप्तदशः अन्नाद्यस्यावरुध्यै अवरुध्या अथो प्रयैव तेन जायन्ते एकविंशो भवति प्रतिष्ठित्यै अथो प्रतिष्ठित्या इति प्रतिष्ठित्यै अथो इत्यथो एवात्मन् दधते त्रिनवः भवति त्रिनवमिति त्रिनवः विजित्यै त्रयस्त्रिपुंसः त्रयस्त्रिपुंसो भवति त्रयस्त्रिपुंस इति त्रयः त्रिपुंसः प्रतिष्ठित्यै सदोहविर्धारिणः प्रतिष्ठित्या इति प्रतिष्ठित्यै सदोहविर्धारिण एतेन सदोहविर्धारिण इति सदः हविर्धारिणः एतेन षड्रात्रेण यजेन षड्रात्रेणेति षड्रात्रेण यजेनाश्वत्थी आश्वत्थी हविर्धानम् आश्वत्थीरित्याश्वत्थी हविर्धानं च हविर्धानमिति हविः ध्यानं च आग्नेयध्रं च आग्नेयध्रमित्याग्नेयध्रं च भवतः तस्तद्धिसुवर्ग्यं चक्रीवती सुवाहार्यं चक्रीवती भवतः चक्रीवती इति चक्रीवती भवतः सुवर्गस्य लोकस्य स्वर्गस्येति सुवाहार्यस्य समष्ट्या उलूखलबुद्धः समष्ट्यागिति समष्ट्यै उलूखलबुद्धो रूपः उलूखलबुद्ध इत्युलूखलबुद्धः रूपो भवति प्रतिष्ठित्यै प्राञ्चः प्रतिष्ठित्यादिति प्रतिष्ठित्यै प्राञ्चो यान्ति प्राणिर्बहिः सुवर्गः सुवर्गो लोकः स्वर्ग इति सुवहागः लोकः सरस्वत्या यान्ति यान्त्येषः एष वै देवयानः पन्थाः देवयान इति देवायानः पन्थास्तं एवान्वारोहन्ति आक्रोशन्तः आरोहन्तीत्यनो आरोहन्ति आक्रोशन्तो यान्ति आक्रोशन्त इत्याक्रोशन्तः यान्त्यवर्तिम् अवर्तिमेव एवान्यस्मिन् प्रतिषज्य प्रतिष्ठा प्रतिषज्येति प्रतिसज्य प्रतिष्ठां गच्छन्ति प्रतिष्ठामिति प्रतिष्ठां यदा दशशतं कुर्वन्ति उत्थानगो शतायुः उत्थानमित्युत्थानं शतायुः पुरुषः शतायुरिति शता आयुः पुरुषः शतेन्द्रियः शतेन्द्रिय आयुषी शतेन्द्रिय इति शता इन्द्रियः आयुष्येव एवेन्द्रिये प्रतिष्ठन्ति यदा सहस्रं कुर्वन्ति उत्थानगो सहस्रसंमितः सहस्रसंमितो वै सहस्रसंमित इति सहस्रसंमितः असौ लोकः अमुमेव लोकमभिजयन्ति यदा भ्रमीयेत यदा प्रमीयेतेति प्रमीयेत एकमुत्थानं तदुत्थानमित्युत्थानं तीर्थमिति तीर्थम् स्वर्गो लोकस्थिरो भवतु प्रजापतिमब्रुवन् प्रजापते स्वर्गो वैनो लोकस्थिरो भूवन्विच्छेदि यज्ञक्रतुभिरन्वैच्छत् यज्ञक्रतुभिर्वान्वविन्दत् कविष्टिभिरन्वैच्छत् कविष्टिभिरन्वविन्दत् श्रीनामिष्टित्वम् एष्टयो हवैनामारिष्टय इत्याचक्षते परोक्षेण परोक्षप्रियाणि महि देवाः नमो ब्रवीयावते तपसा वैश्राम्यसि अहमुवै तपोऽस्मि मान्नुयेन स्वाहते सत्यं तपो भविष्यति स्वर्गं लोकं वेत्स्यसीति सरेतमाज्ञेयमष्टाकपालं निरभवत् अनुमत्यै चरुं ततो वै तस्य सत्यं तपो भवतु स्वर्गं लोकमविन्दत् सत्यं हलास्य तपो भवति स्वर्गं लोकं विन्दति एतेन हर्षा यजते योजेन देवं वेद जुहोति स्वाहा तपसे स्वाहा स्वाहा प्रजापतये स्वाहा स्वर्गाय लोकाय स्वाहाग्नये सृष्टकृते स्वाहेति
श्रद्धा ब्रवीमि प्रजापते श्रद्धया वैश्राम्यसि अहं वै श्रद्धास्मि मान्नुयस्व सत्या श्रद्धा भविष्यति स्वर्गं लोकं वेत्स्यसीति आग्नेयमष्टाकपालन्निरवपत् श्रद्धायै जलम् अनुमत्यै जलम् ततो वै तस्य सत्या श्रद्धा भवति स्वर्गं लोकमविन्दत् श्रद्धा हवास्य श्रद्धा भवति स्वर्गं लोकं विन्दति एतेन हविषा यजते योगेन देवं वेद सोत्रजुहोति अग्नये स्वाहा श्रद्धायै स्वाहा यै स्वाहा प्रजापतये स्वाहा स्वर्गाय लोकाय स्वाहाग्नये सृष्टकृते स्वाहेति सत्यमब्रवीत् प्रजापते सत्येन वैश्राम्यसि अहं वै सत्यमस्मि सत्यगुं सत्यं भविष्यति स्वर्गं लोकं वेत्स्यसीति एतमाज्ञेयमष्टाकपालं निरभवत् सत्याय चरुम् अनुमत्यै चरुम् ततो वै तस्य सत्यगुं सत्यमभवत् स्वर्गं लोकमविन्दत् सत्यगुं हवा अस्य सत्यं भवति स्वर्गं लोकं विन्दति एतेन हविषा यजते योजेन देवं वेद प्रजुहोति अग्नये स्वाहा सत्याय स्वाहा यै स्वाहा प्रजापतये स्वाहा स्वर्गाय लोकाय स्वाहाग्नये सृष्टकृते स्वाहेति प्रजापते मनसा वैश्राम्यसि अहं वै मनोऽस्मि मान्नुयस्व सत्यं मनो भविष्यति स्वर्गं लोकं वेत्स्यसीति एतमाग्नेयमष्टाकपालन्निरभवत् मनसे चरुम् अनुमत्यै जरुम् ततो वै तस्य सत्यं मनो भवत् स्वर्गं लोकमविन्दत् सत्यगुं हवास्य मनो भवति स्वर्गं लोकं विन्दति एतेन हविषा यजते योजेन देवं वेद सोत्रजुहोति अग्नये स्वाहा मनसे स्वाहा अनुमत्यै स्वाहा प्रजापतये स्वाहा सत्याय लोकाय स्वाहाग्नये सृष्टकृते स्वाहेति चरणमब्रवीत् प्रजापते चरणेन वैश्राम्यसि अहं वै चरणमस्मि मान्नुयजस्वाहे सत्यं चरणं भविष्यति स्वर्गं लोकं वेत्स्यसीति एतमाज्ञेयमष्टाकपालं निरभवत् चरणाय चरुम् अनुमत्यै चरुम् ततो वै तस्य सत्यं चरणं भवति स्वर्गं लोकमविन्दत् सत्यं हवा अस्य चरणं भवति स्वर्गं लोकं विन्दति एतेन हविषा यजते योजेन देवं वेद प्रजुहोति अग्नये स्वाहा चरणाय स्वाहा अनुमत्यै स्वाहा प्रजापतये स्वाहा स्वर्गाय लोकाय स्वाहाग्नये सृष्टकृते स्वाहेति एताः पञ्चस्वर्गस्य लोकस्य द्वारः अनुवित्तयो नाम प्रथमागो रक्षति श्रद्धा द्वितीया सत्यं तृतीया चरणश्चतुर्थी चरणं पञ्चमी हवै स्वर्गं लोकं विन्दति कामचारोऽस्य स्वर्गो लोके भवति एताभिरिष्टिभिर्यजते योजयिना एवं वेद आस्मन्निष्टि पशौ हि वरान् दद्यात् कगुं सञ्जात् यै च भारतेभ्यो वां देवेभ्यः शकेयगुं शकेयं देवेभ्यो वां देवेभ्यः शकेयं देवेभ्यः शकेयगुं शकेयं देवेभ्यो देवेभ्यः शकेयं वेषाय वेषाय शकेयं देवेभ्यो देवेभ्यः शकेयं वेषाय शकेयं वेषाय वेषाय शकेयगुं शकेयं वेषाय त्वा वेषाय शकेयगुं शकेयं वेषाय त्वा वेषाय वेषाय त्वा प्रत्युष्टं प्रत्युष्टं त्वा वेषाय वेषाय त्वा प्रत्युष्टं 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 त्वा प्रत्युष्टगुं रक्षो रक्षः प्रत्युष्टं त्वा प्रत्युष्टगुं रक्षः प्रत्युष्टगुं रक्षो रक्षः प्रत्युष्टं प्रत्युष्टगुं रक्षः प्रत्युष्टा प्रत्युष्टा रक्षः प्रत्युष्टं प्रत्युष्टगुं रक्षः प्रत्युष्टा प्रत्युष्टमिति प्रतीष्टं रक्षः प्रत्युष्टा प्रत्युष्टा रक्षा रक्षः प्रत्युष्टा अराधयो राधयः प्रत्युष्टा रक्षो रक्षः प्रत्युष्टा अराधयः प्रत्युष्टा अराधयो राधयः प्रत्युष्टा प्रत्युष्टा अराधयो धूर्धूरराधयः प्रत्युष्टा प्रत्युष्टा अराधयो धूर् प्रत्युष्टा इति प्रतीष्टाः अराधयो धूर्धूरराधयो राधयो धूरस्यसि धूरराधयो राधयो धूरसि धूरस्यसि धूर्धूरसि धूर्बधूर्वासि धूर्धूरसि धूर्वा धूर्बधूर्वास्यसि धूर्बधूर्वा
धूर्वन्तं धूर्वन्तं धूर्वास्यसि धूर्वधूर्वन्तं धूर्वधूर्वन्तं धूर्वन्तं धूर्वधूर्वधूर्वन्तं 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 धूर्वा धूर्वन्तं धूर्वधूर्वधूर्वन्तं धूर्वन्तं धूर्वतन्तं धूर्वधूर्वन्तं धूर्वन्तं धूर्वतं धूर्वतन्तं धूर्वधूर्वतं यो यस्तं धूर्वधूर्वतं यः तय्यो यस्तं तय्योऽस्मानस्मान् यस्तं तय्योऽस्मान् योऽस्मानस्मान् यो योऽस्मान् धूर्वति धूर्वत्यस्मान् यो योऽस्मान् धूर्वति अस्मान् धूर्वति धूर्वत्यस्मानस्मान् धूर्वति तं धूर्वत्यस्मानस्मान् धूर्वति धूर्वति तं धूर्वति धूर्वति तं धूर्वधूर्वतं धूर्वति धूर्वति तं धूर्वा धूर्वधूर्वतं धूर्वयं धूर्वतं धूर्वयं धूर्वयं धूर्वधूर्वयं वयं वयं यन्धूर्वधूर्वयं वयं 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 धूर्वामो धूर्वामो वयं वयं धूर्वामः वयं धूर्वामो धूर्वामो वयं वयं धूर्वामस्त्वं धूर्वामो वयं वयं धूर्वामस्त्वं धूर्वामस्त्वं धूर्वामो धूर्वामस्त्वं देवानां देवानां त्वं धूर्वामो धूर्वामस्त्वं देवानां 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 त्वं देवानामस्यसि देवानां त्वं देवानामसि देवानामस्यसि देवानां देवानामसि सस्मितमगुं सस्मितममसि देवानां देवानामसि सस्मितमम् असि सस्मितमगुं सस्मितममस्यसि सस्मितमं पप्रितमं पप्रितमगुं सस्मितममस्यसि सस्मितमं पप्रितमं सस्मितमं पप्रितमं पप्रितमगुं सस्मितमगुं सस्मितमं पप्रितमं जुष्टतमं जुष्टतमगुं सस्मितमगुं सस्मितमं पप्रितमं जुष्टतमं सस्मितममिति सस्मितमं अमृतमं जुष्टतमं जुष्टतमं पप्रितमं पप्रितमं जुष्टतमं वह्नितमं वह्नितमं जुष्टतमं पप्रितमं पप्रितमं जुष्टतमं वह्नितमं पप्रितममिति पप्रितमं जुष्टतमं वह्नितमं वह्नितमं जुष्टतमं जुष्टतमं वह्नितमं देवहूतमं देवहूतमं वह्नितमं जुष्टतमं जुष्टतमं वह्नितमं देवहूतमं जुष्टतममिति जुष्टतमं वह्नितमं देवहूतमं देवहूतमं वह्नितमं वह्नितमं देवहूतममः कृतमः कृतं देवहूतमं वह्नितमम्